पञ्चऋषीन् सह कौशिकान् कुलगुरून् वन्दे महायोगिनः। ॐ अस्मद्गुरुभ्यो नमः। ॐ अस्मत्परमगुरुभ्यो नमः। ॐ अस्मत्परमेष्ठिगुरुभ्यो नमः। ॐ अस्मत्सर्वगुरुभ्यो नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विष्वक्सेनं तमाश्रये। हरिः ॐ तत्सत्। श्री गोविन्द गोविन्द गोविन्द। अस्य श्रीभगवतः महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे 28तमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि षष्ठिसंवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे उत्तरायणे वसन्त ऋतौ चैत्रमासे शुक्लपक्षे षष्ठ्यां शुभतिथौ बृहस्पतिवासरयुक्तायां रोहिणी नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायाम् अस्यां षष्ठ्यां शुभतिथौ श्रीभगवतः श्रीवासुदेवस्य दिव्याज्ञया श्रीवासुदेवप्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीभूमिनीळा पद्मावती नायिका समेत श्री श्रीनिवासस्वामि सन्निधौ अस्याः देवदेव्याः भगवत्याः श्रीपद्मावती महालक्ष्म्याः प्रीत्यर्थं రాజరాష్ట్రాభివృద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణ ఉత్సవానికి సమర్పించుకున్న ఉభయదాతలు మీ గోత్రం, పేరు, నక్షత్రం, మీ శ్రీమతి యొక్క పేరు, నక్షత్రము మరియు మీ పిల్లల యొక్క పేరు, నక్షత్రం, రాశిని మనసులో స్మరించుకోవలసిందిగా కోరుచున్నాం. అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్యానుకూల సిద్ధ్యర్థం అరోగ దృఢగాత్ర వజ్ర శరీరతా సిద్ధ్యర్థం శ్రీ పద్మావతి మహాలక్ష్మ్యాः పరిపూర్ణ కృపా కటాక్ష సిద్ధ్యర్థం శ్రీపాంచరాత్ర భగవత్శాస్త్ర మార్గేణ కళ్యాణమహోత్సవం ఆచార్యముఖేన కరిష్యే. శ్రీ పద్మావతి ప్రీయతాం ప్రీయతాం భగవతి పద్మావతి. మంగళవాద్యం. सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्. ನಮಃ ಪದ್ಮಾವತ್ಯೈ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ, ಸುಸ್ವಾಗತ. ಬಂದ ಭಕ್ತರಿಂದ, ಪಾಲ್ಗೊಂಡ ಭಕ್ತರಿಂದ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಮಾಡಿಸಿದ್ದಾರೆ. ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೆ ಪ್ರತಿನಿತ್ಯವೂ ಕೂಡ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಆ ನಿಟ್ಟಿನಲ್ಲಿ ಇಂದಿನ ದಿನವೂ ಕೂಡ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದೊಂದಿಗೆ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಆರಂಭಿಸ್ತಾ ಇದ್ದಾರೆ. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭ ಮಾಡತಕ್ಕಂತಹದ್ದು. ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ. ಅಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನವನ್ನು ಮಾಡಿ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟುತ್ತಾರೆ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟಿ ತದನಂತರ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡುತ್ತಾರೆ. ಹೀಗೆ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ತದನಂತರ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ಸ್ವಾಮಿಗೂ ತಾಯಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ ಬರುವಂತೆ ಮಾಡಿ, ಅದರ ಮೇಲೆ ಪುಷ್ಪಮಾಲೆ ಬರುವಂತೆ ಮಾಡಿ, ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಕೂಡ ಅರ್ಪಿಸಿ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನದಲ್ಲಿಯೇ ಇರಿಸಿ ನಂತರ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡ್ತಾರೆ. ತದನಂತರ ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣೆ, ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಇದ್ದರೆ, ವೇದ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದರೆ, ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನು ಸ್ತುತಿಸ್ತಾ ಇದ್ದರೆ, ವೇದ ಮಂತ್ರಗಳನ್ನು ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಕೇಳುತ್ತಾ ಕೈಂಕರ್ಯಗಳನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಕೃತಕೃತ್ಯರಾಗ್ತೇವೆ. ಈ ರೀತಿಯಾಗಿ ತಾಯಿ ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾದ ಕಾರಣ ತನ್ನ ಈ ಉತ್ಸವದಲ್ಲಿ ವೇದ ಪಂಡಿತರಿಂದ ವೇದ ಪಾರಾಯಣ ರೂಪವಾದ ಸೇವೆಯನ್ನು ವಿಶೇಷವಾಗಿ ಪಡೆದುಕೊಳ್ಳುತ್ತಾಳೆ. ಅಂತಹ ವೇದ ಮಂತ್ರಗಳನ್ನು ನಾವು ಕೇಳುತ್ತಾ ತಾಯಿಯ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ನೆರವೇರಿಸುವಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ವೈಭವವನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಪದ್ಮಪ್ರಿಯಳಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯರಾಗಿರ್ತಕ್ಕಂತಹದ್ದು ಸ್ವಾಮಿಯ ಗುಣಗಾನ. ಅಂತಹ ಸ್ವಾಮಿಯ ಗುಣಗಾನವನ್ನು ಮಾಡುತ್ತಾ ಸ್ವಾಮಿಯ ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡ್ತಾ ತಾಯಿಯಲ್ಲಿ ಭಕ್ತಿಯನ್ನು ನಾವು ಮಾಡುತ್ತಾ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಪದ್ಮಪ್ರಿಯಳಾಗಿರ್ತಕ್ಕಂತಹ ಪದ್ಮಾವತಿ ಕಲ್ಯಾಣಪುರದಲ್ಲಿ ನೆಲೆಸಿ ಭಕ್ತ ಕೋಟಿಯನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಇದ್ದಾಳೆ. ಅಂತಹ ತಾಯಿಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಲೋಕ ಕಲ್ಯಾಣಾರ್ಥವಾಗಿ ನಡೆಸ್ತಾ ಇರತಕ್ಕಂತಹ ಕಾರ್ಯಕ್ರಮವಾಗಿದೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಕೌಶೇಯ ಪೀತವಸನಾಂ ಅರವಿಂದ ನೇತ್ರಾಂ ಪದ್ಮದ್ವಯಾಭಯವರೋದ್ಯತ ಪದ್ಮಹಸ್ತಾಂ ಉದ್ಯರ್ಚ ತಾರ್ಕಸದೃಶೀಂ ಪರಮಾಂಕ ಸಂಸ್ಥಾಂ ಧ್ಯಾಯೇದ್ ವಿಧೀಶನುತ ಪಾದಯುಗಾಂ ಜನಿತ್ರಿಂ. ಬ್ರಹ್ಮಾದಿ ದೇವತೆಗಳ ವಿಶೇಷವಾದಂತಹ ಭಕ್ತಿ ಆ ತಾಯಿಯ ಪಾದಪದ್ಮಗಳಲ್ಲಿರುವಂತಹದ್ದಾಗಿದೆ. ಅಂತಹ ತಾಯಿಯನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಭಜಿಸ್ತಾ ಇದ್ದೇವೆ. ಕೌಶೇಯ ಪೀತ ವಸನವನ್ನು ಧರಿಸಿದ್ದಾಳೆ. ಅಂತಹ ಆ ತಾಯಿಯ ಪಾದಪದ್ಮಗಳನ್ನು ಪದ್ಮಪ್ರಿಯಳಾಗಿರ್ತಕ್ಕಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ನಾವು ಭಜಿಸುತ್ತಾ ಈ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ಧನ್ಯರಾಗೋಣ. ಶ್ರೀನಿವಾಸ ದೇವರ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣವನ್ನು ಮಾಡಲಿಕ್ಕೆ ಸಂಸಿದ್ಧರಾಗ್ತಾ ಇದ್ದಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನು ಸ್ತುತಿಸುತ್ತಾ ಇದ್ದರೆ ಅದು ಧ್ವನ್ಯಾತ್ಮಕವಾಗಿರಬಹುದು ಅಥವಾ ವರ್ಣಾತ್ಮಕವಾಗಿರಬಹುದು, ಯಾವುದೇ ಶಬ್ದ ಇರಲಿ, ಆ ಎಲ್ಲ ಶಬ್ದಗಳಿಂದಲೂ ಕೂಡ ಪರಮ ಮುಖ್ಯ ವೃತ್ತಿಯ ಪ್ರತಿಪಾದ್ಯನಾದಂಥವನು ಸ್ವಾಮಿ ಶ್ರೀ ಶ್ರೀನಿವಾಸ. ಅಂತಹ ಶ್ರೀನಿವಾಸನ ಅತ್ಯಂತ ಪ್ರೀತಿಗೆ ಪಾತ್ರಳಾದಂತಹ ಪದ್ಮಾವತಿ ಇವರೀರ್ವರ ಪರಮಾನುಗ್ರಹವನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾ ನಾವು ತಿರುಚಾನೂರಿನಲ್ಲಿ ನಡೀತಾ ಇರತಕ್ಕಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ. ಕುರು ಭುಂಕ್ಷ್ವ ಚ ಕರ್ಮ ನಿಜಂ ನಿಯತಂ ಹರಿಪಾದ ವಿನಮ್ರಧಿಯಾ ಸತತಂ ಹರಿರೇವ ಪರೋ ಹರಿರೇವ ಗುರುರ್ ಹರಿರೇವ ಜಗತ್ ಪಿತೃಮಾತೃಗತಿ. ಲೋಕಕ್ಕೆಲ್ಲ ತಂದೆ ತಾಯಿಗಳು ಶ್ರೀನಿವಾಸ ದೇವರು, ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು, ಇವರೀರ್ವರನ್ನು ಭಜಿಸುತ್ತಾ ನಾವು ನಮ್ಮ ಈ ಸಮಯವನ್ನು ಸಾರ್ಥಕಪಡಿಸಿಕೊಳ್ಳೋಣ. ಇದು ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಮತ್ತು ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮ. ಕಲಶ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಕಲಶದಲ್ಲಿ ಗಂಗಾದಿ ಸಕಲ ತೀರ್ಥಗಳನ್ನು ಆಹ್ವಾನಿಸಿದ್ದಾರೆ. ಇದಾದ ನಂತರ ಅಲ್ಲಿ ರಕ್ಷಾಬಂಧನ ಕೈಂಕರ್ಯವನ್ನು ಆರಂಭಿಸುವಂತಹದ್ದು. ಆ ಕಲಶದ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ, ಆ ತೆಂಗಿನಕಾಯಿ ಮೇಲೆ ದಾರಗಳನ್ನು ಇರಿಸ್ತಾರೆ. ನಂತರ ಯಜ್ಞೋಪವೀತವನ್ನು ಇರಿಸುತ್ತಾರೆ. ಅವುಗಳನ್ನೆಲ್ಲವನ್ನು ಕೂಡ ಇಟ್ಟು ನಂತರ ಭಜಿಸುವಂತಹದ್ದು, ಪೂಜೆಯನ್ನು ಮಾಡ್ತಕ್ಕಂತಹದ್ದು. ಹೀಗೆ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಾರೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣವನ್ನು ಆರಂಭಿಸ್ತಾ ಇದ್ದಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ನಾವೆಲ್ಲರೂ ಕೂಡ ಈ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ಕೃತಕೃತ್ಯರಾಗೋಣ. ನಾವು ಮಾತ್ರ ಅಲ್ಲ, ನಮ್ಮ ಬಂಧುಗಳನ್ನು, ಬಾಂಧವರನ್ನು, ಮಿತ್ರರನ್ನು ಕೂಡ ತಿಳಿಸಿ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಅವರನ್ನು ಕೂಡ ಪ್ರಚೋದಿಸಿ ನಮ್ಮ ಕರ್ತವ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ನಿಭಾಯಿಸೋಣ. ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ, ಪದ್ಮಾವತಿ ರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ. ಪದ್ಮಪ್ರಿಯೇ ಪದ್ಮಿನಿ ಪದ್ಮಹಸ್ತೆ ಪದ್ಮಾಲಯೇ ಪದ್ಮದಳಾಯತಾಕ್ಷಿ ವಿಶ್ವಪ್ರಿಯೇ ವಿಷ್ಣು ಮನೋನುಕೂಲೆ ತ್ವತ್ಪಾದಪದ್ಮಂ ಮಯಿ ಸನ್ನಿಧತ್ಸ್ವ. ನಿನ್ನ ಪಾದಪದ್ಮಗಳನ್ನು ನಮ್ಮ ಹೃದಯ ಮಂದಿರದಲ್ಲಿರಿಸಿ ನಮ್ಮನ್ನು ಉದ್ಧರಿಸು ಹೇ ತಾಯಿ ಪದ್ಮಾವತಿ ಎಂಬುದಾಗಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಕಳಕಳಿಯಿಂದ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸೋಣ. ಲೋಕ ಸಮಸ್ತ ಸುಖಿನೋ ಭವಂತು ಎಂಬುದಾಗಿ ಲೋಕದ ಕಲ್ಯಾಣವನ್ನು ಪ್ರಾರ್ಥಿಸುತ್ತಾ ತಾಯಿ ಮತ್ತು ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯ ಜೀವಿಗಳಾಗೋಣ. ಆ ತಾಯಿಯು ನಮ್ಮೆಲ್ಲರನ್ನು ಅನುಗ್ರಹಿಸಲಿಕ್ಕಾಗಿ ಪ್ರತಿನಿತ್ಯವೂ ಕೂಡ ಭಕ್ತರಾದ ನಮ್ಮೆಲ್ಲರಿಂದ ಉತ್ಸವವನ್ನು ಪಡೆದುಕೊಳ್ತಾ ಇದ್ದಾಳೆ, ಕಲ್ಯಾಣೋತ್ಸವವನ್ನು. ಅಂತಹ ಆ ತಾಯಿಯಲ್ಲಿ ಸರ್ವಮಂಗಳ ಮಾಂಗಲ್ಯೆ ಶಿವೇ ಸರ್ವಾರ್ಥ ಸಾಧಿಕೆ ಶರಣ್ಯೆ ತ್ರ್ಯಂಬಕೆ ದೇವಿ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಎಂಬುದಾಗಿ ಆ ತಾಯಿಯಲ್ಲಿ ನಮನಗಳನ್ನು ಸಲ್ಲಿಸೋಣ. ಸಲ್ಲಿಸುತ್ತಾ ಇದು ಅತ್ಯಂತ ವೈಭವದಿಂದ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದಲ್ಲಿ ನಡೀತಾ ಇದೆ ಈ ಕಾರ್ಯಕ್ರಮ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದ ನೇರ ಪ್ರಸಾರವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ಬಹಳ ಸೌಹಾರ್ದತೆಯಿಂದ ನಮ್ಮೆಲ್ಲರೊಂದಿಗೆ ಹಂಚಿಕೊಳ್ತಾ ಇದ್ದಾರೆ. ಇಂತಹ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವ ಭಾಗ್ಯ ಇದು ನಮ್ಮದಾಗಿದೆ. ಅತ್ಯಂತ ಸುಂದರವಾದ ರೀತಿಯಿಂದ ಅಲಂಕೃತನಾದಂತಹ ಶ್ರೀನಿವಾಸನನ್ನು ಒಂದು ಸಿಂಹಾಸನದಲ್ಲಿ ನಾವು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಮತ್ತೊಂದು ಕಡೆ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಕೂಡ ಬಹಳ ಸುಂದರವಾದ ರೀತಿಯಿಂದ ಅಲಂಕೃತರಾಗಿ ನಮ್ಮೆಲ್ಲರ ಮನಸ್ಸಿಗೆ ಮುದವನ್ನು ಉಂಟು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಕೃಪಾಪೂರ್ಣವಾದ ದೃಷ್ಟಿಯನ್ನು ಇವರೀರ್ವರು ಕೂಡ ಭಕ್ತ ಜನರ ಮೇಲೆ ಬೀರುತ್ತಾ ಇರುವಂತಹದ್ದು. ಇಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ನಮ್ಮೆಲ್ಲರ ಜೀವನದಲ್ಲಿ ಕಲ್ಯಾಣವನ್ನು ತಂದು ಕೊಡತಕ್ಕಂತಹ ಕಾರ್ಯಕ್ರಮ ಆಗಿದೆ. ನಮಃ ಪದ್ಮಾವತಿ. ಪ್ರೋಕ್ಷಾಮಿ ಬರ್ಹಿಷೇ ತ್ವಾಜುಷ್ಟಾಂ ಪ್ರೋಕ್ಷಾಮಿ ಬರ್ಹಿರಸಿ ಶ್ರುಭ್ಯಸ್ತ್ವಾಜುಷ್ಟಂ ಪ್ರೋಕ್ಷಾಮಿ ಆದಿತ್ಯೈ ವ್ಯುಂದ ನಮಸಿ ವಿಷ್ಣೋ ಸ್ತುಪೋಸೆ पूर्णं व्रतसंवासृणामि स्वासस्था देवेभ्यः भूपतये स्वाहा भुवनपतये स्वाहा भूतानां पतये स्वाहा गन्धर्वस्वाहा विश्वावसपरे दधातु विश्वस्य सृष्ट्यै यजमानस्य परिधिरस्यग्निर्लेलितः इन्द्रस्य बाहुरसि दक्षिणो विश्वस्यारिष्ट्यै यजमानस्य परिधिरस्यग्निर्लेलितः मित्रावरुणोत्तरतः परे धत्तां ध्रुवेण धर्माणा विश्वस्यारिष्ट्यै यजमानस्य परिधिरस्यग्निर्लेलितः वेतिहोत्रं वागवेद्युमन्तज्ञसमे धीमहि अग्ने बृहन्तामध्वरे समिदसि सूर्यस्त्वा पुरस्तात् पातु कस्याश्चिदभिशस्त्यै सवितुर्बाहोस्थाः ऊर्णं मृदसं त्वा शृणामि श्वासस्थं देवेभ्यः आत्वा वसवो रुद्रा आदित्याः सदन्तो। घृताच्चासि जुहोर्नाम सेदं प्रियेण धाम्नाः प्रिय सदसि सेदा घृताच्चस्योपभृन्नाम सेदं प्रियेण धाम्नाः प्रिय सदसि सेदा घृताच्चासि ध्रुवा नाम सेदं प्रियेण धाम्ना प्रिय सदसि सेद प्रियेण धाम्ना प्रिय सदसि सेदा ध्रुवा आसदं वृष विष्णो पाहि पाहि यज्ञं पाहि यज्ञपादिं पाहि मा यद्यन्यम् अग्ने वाजजिद्वाजं त्वा सरिष्यन्तं वाजजितज्ञसम्मार्ज्मे नमो देवेभ्यः स्वधा पितृभ्यः स्वयमे मे भूयास्तम् अस्कन्नमद्याद्यं देवेभ्यः सम्भ्रियासम् अघ्रेणा विष्णो मा त्वा वक्रमिषम् वसोमते मग्नते छायामुपस्थेषं विष्णो स्थानमसे यत इन्द्रो वीर्यमकृणोदोर्ध्वोऽध्वर आस्थात् अग्नेवेर्होत्रं वेदोत्यम् अवदां द्वाद्या वा पृथिवे अवत्वं द्या वा पृथिवे स्विष्टकदेवेभ्य इन्द्र आद्येन हविषा भूत् स्वाहा सञ्ज्योतिषा ज्योतेः अत्र पितरो मादयध्वं यथा भागमावृषायध्वाम् अमे मदन्त पितरो यथा भागमावृषायिषता उपाहोता पृथिवे मातोपमां पृथिवे माता ह्वयताम् अग्निराग्नेद्रात् स्वाहा उपाहुतो द्योष्पितोपमां द्योष्पिता क्वायताम् अग्निराग्नेद्रात् स्वाहा मयेदमिन्द्र इन्द्रियं दधात्वस्मान् रायो मघवानस्य चन्दाम् अस्माकज्ञसन्त्वाशिषः सत्यानः सन्त्वाशिषाः अग्ने वाजजिद्वाजं त्वा सहस्रवाग्ञसं वाजजितज्ञसम्मार्जिमे देवासवितरेतं त्वा वृणते बृहस्पतिं ब्रह्माणम् तदहं मनस प्रब्रवीमि मनो गायत्र्यै गायत्रे तृष्टुभे तृष्टुभ्यगत्यै जगत्यनुष्टुभे अनुष्टुप्रजापतये प्रजापतिर्विश्वेभ्यो देवेभ्यः बृहस्पतिर्देवानां ब्रह्माहं मनुष्याणां भूर्भुवः स्वर्निरस्तः पाप्मेदमहं बृहस्पते सदसि दामे मित्रस्य त्वा चक्षुषा प्रत्यक्षे देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् ओष्णो हस्ताभ्याम्। प्रते गृह्णामि पृथिव्यास्त्वानाभौ सादयाम्यदित्या उपस्थे देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुभ्यां पोष्णाहस्ताभ्याम् आदधेऽग्नेष्ट्वास्येन प्राश्नामि बृहस्पतिर्मुखेन या अप्सन्तर्देवतास्था इदग्शमयन्तो स्वाहा कृतं जठरमिन्द्रस्य गच्छ घसिना मे मा संवृद्धा ऊर्ध्वं मेनाभेस्येदा इन्द्रस्य त्वा जठरे सादयामि प्रजापतिर्भागोऽस्योर्जस्वान् पयस्वान् प्राणापानौ मे पाहि समानौ व्यानो मे उदानौ व्यानो मे पाहि ऊर्जस्योर्जम्मये ध्यक्षेतरसे मामे क्षेष्ठा अमुत्रामुष्म्यलोकैः च एषा ते अग्ने समित्तया वर्धस्व चाचप्यायस्व वर्धिषेमहे च वयमा च प्यासिषीमहे एतत्ते देवसवितर्यज्ञं प्राहुर्बृहस्पतये ब्रह्मणे तेन यज्ञमवतेन यज्ञपातिं माम वा मनो ज्योतिर्जुषतामाज्यस्य बृहस्पतिर्यज्ञमिमन्तानोतो अरेष्टं यज्ञज्ञसमिमन्दधातु विश्वे देवास इह मादयन्तावो प्रतिष्ठा अग्ने सोमयोरुज्यति मनोर्जेषं वाजस्य मा प्रसवेन प्रोहामि अग्ने सोमौ तमपनुदतां योऽस्मान् वेष्टयं च वयं विष्मः विष्मो वाजस्यैनं रसवेनापोहामि इन्द्राग्न्यारुज्येति मनोज्येषं वाजस्य मा प्रसवेन प्रोहामि इन्द्राग्ने तमपनुदतां योऽस्मान् वेष्टयं च वयं विष्मो वाजस्यैनं प्रसवेनापोहामि पशुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वा सञ्जानाधान्या वा पृथिवे मित्रावरुणो त्वा वृष्ट्या पदाम् व्यन्तवयोरिप्तरिहाणामरुतां पृषदें गच्छा वसा पृष्णग्भूत्वा दिवं गच्छ ततो न वृष्टिमावाह चक्षुष्पासि चक्षुर्मे पाहि यं पारध्यं पर्यदत्था अग्ने देव पणिभिर्गुह्यमानः तन्त एतमनुजोषं भराम्येषणे त्वदापचेतयाः तै अग्ने प्रियं पाथोपेतम् सर्गश्रवभागास्थेषा बृहन्तः प्रस्तरेष्टा परिदयश्च देवोः। इमां वाचामभिविश्वे गृणन्त आसद्यास्मिन् बर्हिषे मादयध्वग् स्वाहा पाट् घृता चेस्तोधुर्योपातग् सुम्नस्थ सुम्नमाधत्तम् अग्नेः दप्तायोषितमपाहि मादित्यो पाहि प्रसिद्ध्यै पाहि दुरेष्ट्यै पाहि दुरात्मन्यै अविषण्णपितं कृणु सुषदायो नो स्वाहा वाट् अग्न ए संवेशपातये स्वाहा सरस्वत्यै यशो भगिन्यै स्वाहा ओलोकाले मोसाले यच्च सोर्पासिश्लेष दृषदि यत्कपाले पुत्रषो विप्रषः सञ्जोमि सत्याः सन्तो यजमानस्य कामा स्वाहा आप्यायतां ध्रुवा हविषा घृतेन यज्ञं यज्ञं प्रचेदेवयद्भ्यः सूर्याय ओदो आदित्या उपस्थ उरुधार पृथिवी यज्ञ अस्मिन् देवा गातुवेदो गातुमित्वा गातुमेता मनसस्पत इमं एव यज्ञज्ञ स्वाहा पादे दाः सम्बर्हिरन्ताग्हविषा घृतेन समादित्यैर्वसोभिः सम्मरुद्भिः समिन्द्रो विश्वदेवेभिरन्ता दिव्यन्नभो गच्छतु यत्स्वाहा कस्त्वा विमुञ्चति सत्त्वा विमुञ्चति कस्मै त्वा विमुञ्चति तस्मै त्वा विमुञ्चति पोषाय रक्षसां भागोऽसि वेषोऽस्यपवेषोद्वेषतो ग्रीवा उपवेविद्धि वेषा अग्ने सुभगधारयेह वृद्धा कर्मण्या अनपायिनो यथासम् यः मित्वा सुभग सौभागाय पुरोत्तमम् पुरोहोतश्रवश्यन् संवर्चसा पयसा सन्तनोभिरगन्महिमनस सग् शिवेन त्वष्टा स्वदत्रो विदधातुरायो नो मार्ष्ट तन्वो यद्विलिष्टाम् यज्ञसञ्जात उपचा शिवे मे सन्दिष्टस्वारिष्टे मे सन्दिष्टस्व षष्टे मे सन्दिष्टस्वा दिवि विष्णुर्व्यक्रज्ञस्तजागतेन छन्दसा ततो निर्भक्तः योऽस्मान् वेष्टियं च वयं विष्मः अन्तरिक्षे विष्णुर्व्यक्रज्ञस्तत्रेष्टोभेन छन्दसा ततो निर्भक्तः योऽस्मान् वेष्टियं च वयं विष्मः पृथिव्यां विष्णुर्व्यक्रज्ञस्तगायत्रेण छन्दसा ततो निर्भक्तः योऽस्मान् वेष्टियं च वयं विष्मः अस्मादन्नादस्य प्रतिष्ठाय अगन्म स्वाहा सञ्जातेषा भूमा। स्वयंभोरसि श्रेष्ठो रश्मिर्वर्चोद असि वर्चो मे देहि। वृत्रस्य कणेन कासि चक्षुर्दा असि चक्षुर्मे देहि। चित्पतिर्मा पुनातु वाक्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छद्रेण पवित्रेण सूर्यस्य रश्मिभिः। तस्य ते पवित्रपदे पवित्रपोतस्य यत्कामः पुणे तच्छगेयम्। आवो देवास ईमहे वामं प्रायध्यध्वरे। आवो देवास आशिषो यज्ञियासो हवामहे। स्वाहा यज्ञं मनसः स्वाहोरोरन्तरिक्षात्। स्वाहा वा पृथिवीभ्याग स्वाहा वाताधारभे। पृथिव्यां विष्णुर्व्यक्रग्रस्तगायत्रेण छन्दसा ततो निर्भक्तः। योऽस्मान् वेष्टियं च वयं विष्मः। अस्मादन्नादस्य प्रतिष्ठाया अगन्म स्वाहा। सञ्ज्योतिषा भूमा स्वयंभोरसि श्रेष्ठो रश्मिर्वर्चोदा असि वर्चो मे देहि। सूर्यस्यावृतमन्वावर्ते। अग्ने गृहपते सुगृहपतिरहं त्वया गृहपत्या भूयासम्। सुगृहपतिस्त्वं मया गृहपत्या भूयाः। अस्थोरिणो गार्हपत्यानि सन्तु शतज्ञहिमाः। दिग्मनस्तेजसा सज्ञसि साधि सूर्यस्य मृतमन्वावर्ते। पुरुविष्णो विक्रमस्वरुक्षयायनस्कृधि। घृतं हृदयो न पिबप्रप्रायज्ञपतिन्दिरा। ततोऽसि तन्तोरस्य नो मादनुः। अस्मिन् यज्ञे स्याज्ञसाधुकृत्यायामस्मिन्नन्यस्मिन् लोके। इदं मे कर्मेदं वीर्यं पुत्रो न सन्तानोतो। अग्ने व्रतपते व्रतमाचारिषं तदशकं तन्मे राधि। इदमहं य एवास्मि स एवास्मि। अग्नये कव्यवाहनाय स्वाहा। सोमाय पितृमते स्वाहा। अपाहता असुरा रक्षाज्ञशिवे दिशदाः। ये रूपाणि प्रतिमुञ्चमाना असुराः सन्तः स्वधया चरन्ति। परापुरो निपुरो ये भरन्त्यग्निष्टान् लोकात् प्रणोदात्यस्मात्। अत्र पितरो मादयध्वं यथा भागमावृषायध्वम्। अमे मदन्त पितरो यथा भागमावृषा इषता। नमो वः पितरः सुष्माय नमो वः पितरस्तपसे। नमो वः पितरो यज्जीवन्तस्मै नमो वः पितरो रसाय। नमो वः पितरो घोराय मन्यवे स्वधायैव पितरो नमः। एतद्वः पितरो वासो गृहान्न पितरो दत्ता उदायुषास्त्वायुषोत्पर्जन्यस्य धामभिः उदस्थाममृता अनो अधत्त पितरो गर्भं कुमारं पुष्करस्रजम् यथेह पुरुषो सत् ऊर्जं वहन्तेरमृतं घृतं पयः कीलालं परिस्रुतम् स्वधास्थ तर्पयत मे पितॄन् समिधाग्न्यन्दो वस्यत घृतैर्बोधयतातिथिम् आस्मिन् हव्याजोहोतना सुसामिधाय शोचिषे घृतं तीव्र जुहोतना अग्नये जातवेदसे तन्त्वा समिद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्चोचायविष्ठ्या उपत्वाग्नेहविष्मतेर्घृताचेर्यन्तो हर्यत जुषस्व समेधो मम भूर्भुवस्वर्द्यौरेव भूम्ना भूमेरिव वरिम्णा तस्यास्ते पृथिवीदेवयजने पृष्ठेऽग्निमन्नादमन्ना यायादधे आयङ्गो प्रश्नेरक्रमेदसादन्मातरं पुरः पितरं च प्रयन् स्वाहा अन्तश्चरति रोचनास्य प्रणदपानदि यज्ञन्महिषो दिवम् तृज्ञश्रद्धामविराजति वाक्पादङ्गाय धीयते। अग्निज्योतिषं त्वा वायुमतीं प्राणवतीं स्वर्गाग्स्वर्गायोपदधामि भास्वतीम् अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा। सहस्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानाथमग्यस्तपन्नमितपन् रोचनो रोचमानशोभन शोभमान कल्याणः। ज्योतिषं त्वा वायुमतीं प्राणवतीं स्वर्गाग्स्वर्गायोपदधामि भास्वतीम् अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा। सूर्यज्योतिषं त्वा वायुमतीं प्राणवतीं स्वर्गाग्स्वर्गायोपदधामि भास्वतीम् सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा। सजोर्देवेन सवित्रा सजोरात्रेन्द्रवत्या जुषाणो अग्निर्वेतु स्वाहा। सजोर्देवेन सवित्रा सजोरुषसेन्द्रवत्या जुषाणः सूर्यो वेतु स्वाहा। ॐ इदं विष्णुर्विचक्रमे त्रिदानि दधे पदं समूढमस्य पगुं सुरे सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति कृतेन स्वाहा। ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। వచ్చెను అలమేలు మంగ, వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ, వచ్చెను అలమేలు మంగ. బంగారు చేది విడీలు పూని, బంగారు చేది విడీలు పూని, శృంగారవతులు వేవేలో రాగా. బంగారు చేది విడీలు పూని, శృంగారవతులు వేవేలో రాగా. రంగైన విల్జామరలు వీవ, రంగైన విల్జామరలు వీవ, మాంగళ్యలీల సొంపగు జవరాలు, మాంగళ్యలీల సొంపగు జవరాలు. వచ్చెను అలమేలు మంగ, ఈ పచ్చల కడియాల పణతి చలంగ. వచ్చెను అలమేలు మంగ. తేనియలోలుక. Yeah.